దేవీ నవరాత్రుల ఉత్సవాలు వారాహి శ్యామల అమ్మవార్లకు విశేష హోమాలు వివరాల కొరకు సంప్రదించండి. నమో వాచస్పతయే నమో విష్ణవే బృహతే కరోమి. ఓం శాంతి శాంతి శాంతి. అపవిత్రః పవిత్రో వా సర్వావస్థాంగతోపి వా యస్మరేత్ పుండరీకాక్షం సబాహ్యాభ్యంతరశుచిః. పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షః ఆచమ్య. ఓం కేశవాయ స్వాహ. ఓం నారాయణాయ స్వాహ. ఓం మాధవాయ స్వాహ. ఓం గోవిందాయ నమః. విష్ణవే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. శ్రీధరాయ నమః. ఋషికేశాయ నమః. పద్మనాభాయ నమః. దామోదరాయ నమః. సంకర్షణాయ నమః. వాసుదేవాయ నమః. ప్రద్యుమ్నాయ నమః. నిరుద్ధాయ నమః. పురుషోత్తమాయ నమః. అధోక్షదాయ నమః. నారసింహాయ నమః. అచ్యుతాయ నమః. ధనార్దనాయ నమః. ఉపేంద్రాయ నమః. హరయే నమః. శ్రీకృష్ణాయ నమః. శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. ఉత్తిష్టంత భూతపిశాచాః ఏతే భూమిభారకాః ఏతేషాం విరోధేన బ్రహ్మకర్మ సమారభే. ప్రాణాయామే వినియోగః. అంగుళ్యగ్రంథ సంపీడ్యం నిష్పీడ్యం పాపనాశనం. ప్రాణాయామమిదం ప్రోక్తం ఋషిభిః పరికల్పితం. యో దేవస్సవితాస్మాకం ధియో ధర్మాదిగోచరాः ప్రేరేత్ తస్యద్భర్గः తద్వరేణ్యముపాస్మహే. సర్వేషాం భక్తజనానాం సంకల్పకర్తॄణాం ఉపాత్త సమస్తదర్థక్షయద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్యాద్య బ్రహ్మణः ద్వితీయ ప్రార్థే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे वायव्यप्रदेशे कृष्णा गोदावर्योर्मध्यदेशे भाग्यनगरे श्रीमहाकामेश्वराङ्कनिलया महाकामेश्वर्यम्बा श्रीचक्रनगरसाम्राज्ञी ब्रह्मविद्या राजराजेश्वरी त्रयस्त्रिंशत्कोटिदेवता स्वरूपिणी श्री महात्रिपुरसुन्दरी दिव्यचरणसन्निधौ अस्मिन् वर्तमानव्यवहारिकचान्द्रमानेन श्री षष्ठसंवत्सराणां मध्ये विश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ आश्वेजमासे शुक्लपक्षे चतुर्थ्यां तत्कालपञ्चम्यां तिथौ भृगुवासरे विशाखानक्षत्रे विष्कम्भयोगे विष्टिकरणे उपरि भवकर्ण एवं गुणविशेषण विशिष्टायामस्यां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यार्थम् अस्माभिः वाचस्पति वैदिकसंस्थापने क्रियमाणा देव्याः शरन्नवरात्रिमहोत्सवाङ्गत्वेन रेड टीवी वेदमुद्रा न्यूमरालजी द्वारा क्रियमाणा शरन्नवरात्रिमहोत्सवाङ्गत्वेन पंचम दिवसे श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देव्याः महालक्ष्मी स्वरूपिणी श्री ललिता पराभट्टारिका देव्याः प्रीत्यर्थं क्रियमाणा आराधनाङ्गत्वेन संकल्पकर्तॄणां श्रीमतः भारद्वादशगोत्रस्य पुनर्वसु नक्षत्रजातस्य बालसत्यफणिराजनामधेयस्य हस्तानक्षत्रजातायाः स्रवन्तीनाम्या धर्मपत्नी समेतस्य यजमानस्य आरोग्याभिवृद्ध्यर्थं सकलश्रेयोभिवृद्ध्यर्थं ज्येष्ठकुमार्याः शतभिषा नक्षत्रजातायाः सायिनागललिता मैत्रीनामधेवत्याः कनिष्ठकुमार्याः कृत्तिका नक्षत्रजातायाः सायिनाग उदयादित्रीनामधेवत्याः सकलविध विद्याभिवृद्ध्यर्थं सहकुटुम्बस्य श्रीमतः कौण्डिन्यगोत्रस्य निखिलगौडनामधेयस्य भार्गवीनामधेवत्याः रेवन्तनामधेयस्य ध्रुवतेजनामधेयस्य सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं सकलविध धनप्राप्त्यर्थं श्रीमतः पैडिपालगोत्रस्य सुब्रह्मण्यं नामधेयस्य राजलक्ष्मीनामधेवत्याः राज्यलक्ष्मीनामधेवत्याः चरन्नामधेयस्य मोक्षिता नामधेयवत्याः सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं सकलविध प्राप्तमानधनप्राप्त्यर्थं श्रीमतः आत्रेयसगोत्रस्य नरसिंहमूर्तिनामधेयस्य गायत्रीनामधेवत्याः दम्पत्योः सत्सन्तानप्राप्त्यर्थं श्रीमतः माविल्लगोत्रस्य वंशीधरनामधेयस्य पूर्णिमानामधेवत्याः यक्षितानामधेवत्याः निर्वाण सायीनामधेयस्य निवान शिवानामधेयस्य सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं श्रीमतः पैडिपालगोत्रस्य वेङ्कटसूर्यनारायणनामधेयस्य सरोजानामधेवत्याः दुष्यन्तश्रीपवन्नामधेयस्य सहकुटुम्बस्य त्रिपुरसुन्दरीप्रसादेन सकलविध दृष्टिदोषपीडापरिहारद्वारा दम्पत्योः अन्योन्यतासिद्धिद्वारा स्थिरगृहप्राप्त्यर्थं यजमानकुमारस्य सकलविध उद्योगाभिवृद्ध्यर्थं श्रीमतः अक्षिन्तलगोत्रस्य कुमरय्यानामधेयस्य चन्द्रकलानामधेवत्याः सहकुटुम्बस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं श्रीमतः
मल्लेपूलगोत्रस्य सुजन्नामधेयस्य तरणीनामधेयवत्याः दम्पत्योः सत्सन्तानप्राप्त्यर्थं यजमानस्य मधुमेहादि शरीररोगभयनिवृत्तिद्वारा सम्पूर्ण शरीर आरोग्याभिवृद्ध्यर्थं श्रीमतः तानन्दलगोत्रस्य ఏడుకొండలనామధేయస్య అనూషానామధేయవత్యాः లీనావర్షిణీనామధేయవత్యాः వెంకటసాయివారుణీనామధేయవత్యాः సహ కుటుంబస్య ఆయుష్యాభివృద్ధ్యార్థం సహ కుటుంబస్య సకలవిధ రుణబాధానివృత్త్యార్థం శ్రీమతः శివగోత్రస్య బాణేశ్వరనామధేయస్య నళినీనామధేయవత్యాः దీక్షితానామధేయవత్యాः లిఖితానామధేయవత్యాः ఆయుష్యాభివృద్ధ్యార్థం యజమానస్య ఆరోగ్యాభివృద్ధ్యార్థం యజమానకుమార్యాः सकलविध त्रिपुरसुंदरी प्रसादेन प्रभृत्व उद्योगप्राप्त्यर्थं श्रीमतः तिरुमान्दार्लगोत्रस्य गोपालनामधेयस्य माधवीनामधेयवत्याः काव्यश्रीनामधेयवत्याः देवांशीनामधेयवत्याः सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थं श्रीमतः चेगोल्लगोत्रस्य सुब्बारायुडुनामधेयस्य श्रीलक्ष्मीनामधेयवत्याः सुदर्शननामधेयस्य सह कुटुम्बस्य रामसायनामधेयस्य सुकन्यानामधेयवत्याः सह कुटुम्बस्य यजमानस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं स्वर्णप्राप्त्यर्थं यजमानकुमारस्य उद्योगप्राप्त्यर्थं यजमानजामातुः दम्पत्योः सत्सन्तानप्राप्त्यर्थं श्रीमतः आदित्यसेनगोत्रस्य विजयकुमारनामधेयस्य लक्ष्मीनामधेयवत्याः श्रीनिक्नन्दननामधेयस्य आयुष्याभिवृद्ध्यर्थं विद्या संस्था प्राप्त्यर्थं यजमानकुमारस्य विद्याभिवृद्ध्यर्थं श्रीमतः हरितसगोत्रस्य अश्वर्तनामधेयस्य अनितानामधेयवत्याः भार्गवनामधेयस्य ऋषिल्नामधेयस्य रश्मिल्नामधेयस्य सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थं श्रीमतः मुद्दनोलगोत्रस्य इन्द्रारेड्डीनामधेयस्य वेङ्कटसुब्बम्मानामधेयवत्याः ईश्वररेड्डीनामधेयस्य भार्गवीनामधेयवत्याः विश्वतेजारेड्डीनामधेयस्य शशिधररेड्डीनामधेयस्य आयुष्याभिवृद्ध्यर्थं ऋणबाधानिवृत्त्यर्थं विद्याप्राप्त्यर्थं श्रीमतः गोरणसिरिमुल्लगोत्रस्य श्रीरामश्रीनिवासनामधेयस्य सुरेखानामधेयवत्याः सोमेश्वरनामधेयस्य भरणीनामधेयवत्याः आयुष्याभिवृद्ध्यर्थं उद्योगाभिवृद्ध्यर्थं विदेशप्रयाणार्थिनां विदेशप्रयाणसिद्ध्यर्थं विद्यार्थीनां विद्याप्राप्त्यर्थं सर्वेषाम् आरोग्याभिवृद्ध्यर्थं श्रीमतः शिवलङ्कगोत्रस्य निश्शङ्कररावनामधेयस्य नरेन्द्रबाबूनामधेयस्य शैलजानामधेयवत्याः तनुजानामधेयवत्याः फणीन्द्रबाबूनामधेयस्य सह कुटुम्बस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं त्रिपुरसुन्दरी अनुग्रहेण शत्रुबाधानिवृत्तिद्वारा भूविवादी सकल आटंकनिवृत्त्यर्थं कुटुम्बसौख्यप्राप्त्यर्थं कुटुम्बसौख्यसिद्ध्यर्थं अष्टैश्वर्यप्राप्त्यर्थं श्रीमतः सुब्बिपाल्लगोत्रस्य राममोहननामधेयस्य विजयश्रीनामधेयवत्याः भुवन्नामधेयस्य आयुष्याभिवृद्ध्यर्थं विद्याप्राप्त्यर्थं श्रीमतः चण्डीश्वरगोत्रस्य बण्डमल्लय्यनामधेयस्य पद्मानामधेयवत्याः सुरेशनामधेयस्य मञ्जुलानामधेयवत्याः दीक्षितानामधेयवत्याः प्रणवीनामधेयवत्याः श्रीकरनामधेयस्य आरोग्याभिवृद्ध्यर्थं ऋणबाधानिवृत्त्यर्थं श्रीमतः सानकगोत्रस्य मल्लाचारीनामधेयस्य भार्गवीनामधेयवत्याः तेजन्विराट्नामधेयस्य अभीष्टानामधेयवत्याः भाग्यम्मानामधेयवत्याः आयुष्याभिवृद्ध्यर्थं श्रीमतः कौण्डिन्यगोत्रस्य रङ्गुसदानन्दं नामधेयस्य सन्ध्यानामधेयवत्याः आयुष्याभिवृद्ध्यर्थं इष्ट उद्योगप्राप्त्यर्थं श्रीमतः चेगोल्लगोत्रस्य सुब्बरायुडुनामधेयस्य लक्ष्मीनामधेयवत्याः सुदर्शननामधेयस्य सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थं यजमानस्य श्रीलक्ष्मीरसस्नामक व्यापाराभिवृद्ध्यर्थं यजमानकुमारस्य उद्योगप्राप्त्यर्थं वेङ्कटेश्वरलुनामधेयस्य वेङ्कटसुब्बम्मानामधेयवत्याः सह कुटुम्बस्य आरोग्याभिवृद्ध्यर्थं श्रीमतः उल्लुट्लगोत्रस्य रमेशनामधेयस्य यशोदानामधेयवत्याः शरच्चन्द्रानामधेयस्य आयुष्याभिवृद्ध्यर्थं उद्योगप्राप्त्यर्थं श्रीमतः पाञ्चजन्यगोत्रस्य कुमार वेङ्कटेश्वररावनामधेयस्य मोहन
मोहन नागलक्ष्मी नामधेयवत्याः हितेश वेंकटप्रमोद नामधेयस्य आयुष्याभिवृद्ध्यर्थम उद्योगप्राप्त्यर्थम प्राप्तमान धन प्राप्त्यर्थम श्रीमतः शनिशट्लगोत्रस्य रवींद्र नामधेयस्य रानी नामधेयवत्याः यज्ञेश नामधेयस्य ज्ञानेश नामधेयस्य आयुष्याभिवृद्ध्यर्थम स्थिरगृह प्राप्त्यर्थम व्यापाराभिवृद्ध्यर्थम विद्याभिवृद्ध्यर्थम श्रीमतः पच्चनूल्लगोत्रस्य वरुण नामधेयस्य दुर्गा भवानी नामधेयवत्याः दंपत्योः सत्संतान प्राप्त्यर्थम सकलश्रेयोभिवृद्ध्यर्थम श्रीमतः चंदुल्लगोत्रस्य चंदुल्लगोत्रवत्याः शिवपार्वती नामधेयस्य लक्ष्मी भवानी नामधेयवत्याः चैत्रिका नामधेयवत्याः सह कुटुंबस्य आयुष्याभिवृद्ध्यर्थम विद्या प्राप्त्यर्थम श्रेयोभिवृद्ध्यर्थम श्रीमतः काश्यपगोत्रस्य नागराजो नामधेयस्य लक्ष्मी नामधेयवत्याः लीना सौभाग्या नामधेयवत्याः हेमंत कृष्णा नामधेयस्य सह कुटुंबस्य आयुष्याभिवृद्ध्यर्थम श्रीमतः पैडिपालगोत्रस्य वेंकटराव नामधेयस्य नलिनी नामधेयवत्याः वनज कृष्णकांत नामधेयस्य उहाराणी नामधेयवत्याः सह कुटुंबस्य आयुष्याभिवृद्ध्यर्थम कल्याणार्थिनां सकाले पाणिग्रहण योग्यता सिद्ध्यर्थम शत्रुबाधा निवृत्त्यर्थम स्थिरगृह प्राप्त्यर्थम श्रीमतः पोगुनोल्लगोत्रस्य गोत्रवत्याः सुजाता नामधेयवत्याः साईतेज नामधेयस्य अनूह्या नामधेयवत्याः आयुष्याभिवृद्ध्यर्थम सकाले पाणिग्रहण योग्यता सिद्ध्यर्थम श्रीमतः परिकिडुगोत्रस्य राजकुमार नामधेयस्य सरिता नामधेयवत्याः भरत कुमार नामधेयस्य जयंत कुमार नामधेयस्य लक्ष्मी नामधेयवत्याः आयुष्याभिवृद्ध्यर्थम विद्याभिवृद्ध्यर्थम गृहप्राप्त्यर्थम श्रीमतः पमिडिपल्लगोत्रस्य पुल्लाराव नामधेयस्य लक्ष्मी प्रसन्ना नामधेयवत्याः श्री साई स्नेहा नामधेयवत्याः आयुष्याभिवृद्ध्यर्थम उद्योग प्राप्त्यर्थम पाणिग्रहण योग्यता सिद्ध्यर्थम श्रीमतः शेट्टिल्लगोत्रस्य अनिल कुमार नामधेयस्य साई श्वेता नामधेयवत्याः दंपत्योः आजन्मान्तम अन्योन्यता सिद्धिद्वारा सकलविध श्रेयोभिवृद्ध्यर्थम श्रीमतः हरितसगोत्रस्य श्रीश कुमार नामधेयस्य शैलजा नामधेयवत्याः सुशांत नामधेयस्य प्रणीत नामधेयस्य सह कुटुंबस्य आरोग्याभिवृद्ध्यर्थम विद्या प्राप्त्यर्थम श्रीमतः जननीलगोत्रस्य पोषय्या नामधेयस्य मुनिकुमारी नामधेयवत्याः अखिला नामधेयवत्याः वेंकट सत्यललितादेवी नामधेयवत्याः सकल विधारोग्याभिवृद्ध्यर्थम सकल विध ऋणबाधा निवृत्त्यर्थम श्रीमतः मार्कंडेय गोत्रस्य श्रीनिवास नामधेयस्य लक्ष्मी दुर्गा नामधेयवत्याः पीयूष कार्तिकेय नामधेयस्य जोशिता श्री वेंकट कार्ति नामधेयवत्याः रेणुका नामधेयवत्याः सह कुटुंबस्य आरोग्याभिवृद्ध्यर्थम आयुष्याभिवृद्ध्यर्थम स्वगृह प्राप्त्यर्थम उद्योगार्थिनाम उद्योग प्राप्त्यर्थम उद्योगाभिवृद्ध्यर्थम महालक्ष्मी प्रसाद सिद्ध्यर्थम श्रीमतः मोद्गिलसगोत्रस्य रविशंकर नामधेयस्य विजयलक्ष्मी नामधेयवत्याः आयुष्याभिवृद्ध्यर्थम श्रीमतः कौशिकसगोत्रस्य अरुण नामधेयस्य पद्मिनी नामधेयवत्याः ईशा त्रिनयना नामधेयवत्याः रामकृष्ण अगस्त्येन्द्र नामधेयस्य सह कुटुंबस्य आयुष्याभिवृद्ध्यर्थम श्रीमतः कौंडिन्यसगोत्रस्य सुब्रह्मण्यम नामधेयस्य अन्नपूर्णा नामधेयवत्याः आरोग्याभिवृद्ध्यर्थम श्रीमतः कौंडिन्यसगोत्रस्य भास्कर राव नामधेयस्य रामलक्ष्मी नामधेयवत्याः रवि सुब्रह्मण्यन नामधेयस्य पावनी श्रीलक्ष्मी नामधेयवत्याः आयुष्याभिवृद्ध्यर्थम श्रीमतः वसिष्ठसगोत्रस्य अय्यप्प नामधेयस्य देवी नामधेयवत्याः महि सत्यराघवेन्द्र नामधेयस्य कनकराघव कार्तिकेयन नामधेयस्य नागेश्वरी नामधेयवत्याः सह कुटुंबस्य श्रीमतः
अक्षिन्दलगोत्रस्य दयानन्दस्वामिनामधेयस्य कलावतीनामधेयवत्याः ओम प्रकाशनामधेयस्य चैतन्यानामधेयस्य अनिकेतनामधेयस्य सहकुटुम्बस्य श्रीमतः नागिरिगोत्रस्य नागभूषणनामधेयस्य ललितानामधेयवत्याः नवनीतानामधेयवत्याः पवन्नामधेयस्य सहकुटुम्बस्य श्रीमतः कौण्डिन्यसगोत्रस्य उत्तराषाढनक्षत्रे मकरराशौ जातस्य नेति सीतारामकृष्णजितेन्द्रश्रावणकुमारनामधेयस्य सीतारामलक्ष्मीनामधेयवत्याः सहकुटुम्बस्य श्रीमतः कौशिकसगोत्रस्य कामेश्वरशास्त्रीनामधेयस्य सत्यसुधानामधेयवत्याः श्रीनागप्रदीपनामधेयस्य कामेश्वरी प्रवलिकानामधेयवत्याः सहकुटुम्बस्य सर्वेषां श्रीवाचस्पति वैदिक संस्थापक महापोषकाणां राजपोषकाणां नित्यपोषकाणां भक्तजनानां रेड टीवी वेद मुद्रा न्यूमरालजिक शाश्वत महापोषकाणां नित्यपोषकाणां सर्वेषां भक्तजनानां संकल्पकर्तॄणां सर्वेषां क्षेमस्थैर्य धैर्य वीर्य विजया भय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं सकल विध मनोवांछा फलसिद्ध्यर्थं च सर्वेषां सर्वकाल भूमार्ग जलमार्ग वायुमार्ग प्रयाणकालेषु सर्वकाल सर्व अवस्थायां मध्ये च सकल विध प्राणगंड निवृत्ति द्वारा अपमृत्यु अकाल मृत्यु भय निवृत्ति द्वारा अविच्छिन्न आयुष्याभिवृद्ध्यर्थं सर्वेषां शरीरांतर्गत सकल विध रोग भय व्याधि भय निवृत्ति द्वारा संपूर्ण शरीरारोग्याभिवृद्ध्यर्थं उद्योगार्थिनां सकल विध महालक्ष्मी अनुग्रह प्रसादेन सुस्थिर उद्योग प्राप्त्यर्थं महालक्ष्मी अनुग्रह प्रसाद सिद्ध्यर्थं व्यापारार्थिनां सकल विध लक्ष्मी कटाक्षेण व्यापाराभिवृद्ध्यर्थं सकल विध श्रेयोभिवृद्ध्यर्थं विद्यार्थीनां दिन दिन प्रवर्धमान विद्या विनय सुगुण संपन्न सुशीलताभिवृद्ध्यर्थं प्रज्ञा पाटव मेधाभिवृद्धि द्वारा अखंड विद्या पारंगता सिद्ध्यर्थं संतानार्थिनां त्रिपुर सुंदरी प्रसादेन सकल विध पितृऋण विमुक्ति द्वारा सत्संतान प्राप्त्यर्थं पाणिग्रहणार्थिनां सकल विध श्री महात्रिपुर सुंदरी अनुग्रह प्रसादेन आजन्मान्तं सकाले पाणिग्रहण योग्यता सिद्धि द्वारा आजन्मान्तं अन्योन्यता सिद्धि द्वारा कुटुंब सौख्य प्राप्त्यर्थं ऋण विमोचनार्थिनां सकल विध महालक्ष्मी अनुग्रह प्रसादेन धन प्राप्ति द्वारा सकल विध ऋण विमुक्त्यर्थं सर्वेषां सहकुटुम्बानां सकल विध श्रेयोभिवृद्ध्यर्थं यथाशक्ति धर्मकार्य आचरण योग्यता सिद्ध्यर्थं सर्वेषां सहकुटुम्बानां देव्याः परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं अस्माभिः क्रियमाणा देव्याः शरन्नवरात्रि महोत्सवांगत्वेन पंचम दिवसे प्रदोष समये श्री महालक्ष्मी स्वरूपिणी ललिता परा भट्टारिका देव्याः प्रीत्यर्थं यथाशक्ति अर्चना सहित यथाशक्ति अभिषेक सहित यथाशक्ति महालक्ष्मी स्वरूपिणी ललिता परा भट्टारिका देव्याः आराधनाख्यं कर्म करिष्ये कलशाराधनं करिष्ये कलशे गंधपुष्पाक्षतैरभ्यर्च्य ओं कलशस्य मुखे विष्णुः कंठे रुद्रस्समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अंगैश्च सहिताः सर्वे कलशामुसमाश्रिताः ओमा कलशे धावति पवित्रे परिशुच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदगुं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपोऽन्नमापो मृतमापः सम्राडापो छन्दागुस्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवरा परो आप ओम पूजा द्रव्यानि संप्रोक्ष्य देवीं संप्रोक्ष्य आत्मानं च संप्रोक्ष्य पुष्पाक्षतां गृहीत्वा प्रथमतः गणपतिं ध्यात्वा ओम गणानान्त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्री
महालक्ष्मी स्वरूपिणी श्री ललिता महागणाधिपतये नमः। ध्यायामि अनेककोटि प्रार्थनापूर्वक नमस्कारान् समर्पयामि। पुनः पुष्पाक्षतान् गृहीत्वा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। हनुमत लक्ष्मण समेत श्री सीतारामचंद्र परब्रह्मणे नमः। ध्यायामि अनेककोटि प्रार्थनापूर्वक नमस्कारान् समर्पयामि। ओं त्रयस्त्रिगोशत्तन्तवो ये वितत्निरेय इमं यज्ञस्वधया ददन्ते तेषाञ्छिन्नं प्रत्येतद्दधामि स्वाहा घर्मो देवागो अप्येतु। कैलासे कमनीयरत्नखचिते कल्पद्रुमूले स्थितं कर्पूरस्फटिकेन्दुसुन्दरतनुं कात्यायनी सेवितं गङ्गोत्तुङ्गतरङ्गरञ्जितजटाभारं कृपासागरं कण्ठालङ्कृतशेषभूषणमहं मृत्युञ्जयं भावये। त्रयस्त्रिंशत्कोटिदेवतास्वरूपा उमामहेश्वरस्वामिने नमः। सर्वतो भद्रमण्डले स्थितः सर्वदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि। ॐ गौरीमिमाय सलिलानितक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् सक्तुमिवतित उना पुनन्तो यत्र धीरा मनसा वाचमकृता तत्रा सखा यः सख्यान् जानते भद्रैषान् लक्ष्मीर्निहिताधिवाची प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु। ॐ वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतलां कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। कल्लोलोल्लसितामिताब्धिलहरी मध्ये विराजन्मणिद्वीपे कल्पकवाटिका परिवृते कादम्बवाट्युज्ज्वले रत्नस्तम्भसहस्रनिर्मितसभा मध्ये विमानोत्तमे चिन्तारत्नविनिर्मिते जननिते सिंहासनं भावये। दुर्गे कात्यायनी देवी शाम्भवी शङ्करप्रिये मया भक्त्या कृतां पूजां गृहाण त्वं सुरेश्वरी। श्री महालक्ष्मी स्वरूपिणी श्री ललितापराभट्टारिका देव्यै नमः। ध्यायामि ध्यानं समर्पयामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। एनाङ्कानलभानुमण्डलसच्छ्रीचक्रमध्यस्थितां बालार्कद्युतिभासुरां करतलैः पाशाङ्कुशौ बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्भवर्णां शुकां तां त्वां चन्द्रकलावतं समकुटां चारुस्मितां भावये। महालक्ष्मी स्वरूपिणी श्री ललितापराभट्टारिका देव्यै नमः। आवाहयामि आवाहनं समर्पयामि। ॐ तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम्। ईशानादिमहेशरुद्रसतिषड्ब्रह्माण्डपादोन्नतां लक्ष्म्यालङ्कृतदिव्यरत्नविलसत्सिंहासने सुस्थिरे ईषद्भक्तितया त्वदीयचरणां भोजार्चितो वित्तवान् इच्छाज्ञानक्रियात्मिकासनमिदं दास्यामि ते वैष्णवी। श्री महालक्ष्मी स्वरूपिणी श्री ललितापराभट्टारिका देव्यै नमः। नवरत्नखचित हेम सिंहासनं समर्पयामि। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी दुषतां लक्ष्मी ज्ञानसुधार्णवदलेनापूर्यपात्रार्घ्यकं लक्तालङ्कृतपादपङ्कजयुगं संक्षाल्य भक्त्या पुनः लक्ष्मीरञ्जितहेमधामकलशे नापूर्य शीताम्बुना आचम्यार्थमिदं प्रकल्पितमहं गृह्णातु ते शाम्भवी। श्री महालक्ष्मी स्वरूपिणी श्री ललितापराभट्टारिका देव्यै नमः। पादयोः पाद्यं समर्पयामि। कांसोऽस्मितां हिरण्यप्राकारामार्द्रान् ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं ह्रीङ्कारोद्यसुवर्णकल्पितकलाङ्कर सिंहासने ह्रीङ्कारान्तसरस्वती च यमुना गङ्गाजलेरावृतं
ह्रीङ्कारादि समस्तशुद्धकलशे संस्तूयमानं मुदा ह्रीङ्काराङ्कितहेमवर्णमहिमा ह्रीङ्कारनादप्रिये श्रीमहालक्ष्मीस्वरूपिणे श्रीललितापराभट्टारिकादेव्यै नमः। हस्तयोः अर्घ्यं समर्पयामि। ॐ चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे शुद्धैराचमनीयकं तव दलैर्भक्त्या मया कल्पितं कारुण्यामृतमवर्धेतदखिलं सन्तुष्टये कल्प्यतां गङ्गानर्मदपुण्यतोयविमलैरानीय भक्त्या पुनः आशम्यार्थमिदं प्रकल्पितमहं गृह्णातु तेषां भवै। श्री महालक्ष्मी स्वरूपिणे श्रीललितापराभट्टारिकादेव्यै नमः। मुखे आचमनं समर्पयामि। ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थव वृक्षोऽथ बिल्वः तस्य फलानि तपसानदन्तमायान्तरायास्तवाह्य अलक्ष्मीः गोक्षीरैर्मधुशर्करैस्तमिलितं चाद्यन्नवन्निर्मलं भक्त्या नीतमिदं मया च सुभगे सन्नारिकेलाम्बुभिः स्नानार्थं तददामि ते शुभकरे भानुप्रभाभास्वरं वस्त्रं दास्यते त्रिलोकजननी गृह्णेष्व माहेश्वरी। श्री महालक्ष्मी स्वरूपिणी श्रीललितापराभट्टारिकादेव्यै नमः। मधुवर्कं समर्पयामि। ॐ आपोहि स्थामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षुषे यो वश्यवतमोरसस्तस्य भादयते हनः उशतीरव मातरः तस्मा अरङ्गमामवो यस्यक्षयाय जन्मथा आपो जनयथाचनः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उदोत इषवे नमः। नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः। यात इषुष्यवतमा शिवं बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पावकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिजागशीः यामिशङ्गिरिशन्तहस्ते बिभ्रश्यस्तवे शिवाङ्गिरत्रतां कुरमाहि पुंसीः पुरुषं जगतो शिवेन वचसा त्वागिरिशाच्छावदामसि यथा नः सर्वमिद्विगतयक्ष्मको सुमना असतु अध्यवोचत वक्ता प्रथमो देव्योऽभिषगो अहीगुस्त सर्वा आञ्जम्भयन् सर्वा आस्तयातु धान्यः असो यस्ताम्रो अरुण उदवभृस्स मङ्गलः ये चेमागो रुद्रा अभितो दक्षश्रुता सहस्रशो वैशाखो हेड एमहे असव्यो सर्पतनीलग्रीवो विलोहितः उतेनं गोपा अदृशन्नदृशन्नदहार्यः उतेनं विश्वाभूतानि सुदृष्टो मृडयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुचे अथो ये अस्य तत्त्वानो हन्तेभ्यो करन्नमः परमं च धन्वनस्मभयोरार्त्योर्त्यान् याश्चते हस्तैशवः पराता भगवोपा अवतप्यधनस्त्वगो सहस्राक्षिते निशीरिशल्यानां मुखाशिवो नः समना भवा विद्यन्धनः कवर्धना विशल्यो बाणवागो उत अनेशन्नस्येशव आभुरस्य निषङ्गधिः याते हेतर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाया नाततायुधृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतरस्मान् वरुणक्ते विश्वतः अथो य इषुधस्तवारे अस्मिन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिन्दिराय तुषेमते पथीनां पतये नमो नमः बभ्रुषाय व्याधनेन्नानां पतये नमो नमः हरिकेशाय पवीतने विष्टानां पतये नमो नमः भवस्य हेत्ये जगतां पतये नमो नमः रुद्राय तथा विनय क्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वानय कक्षानां पतये नमो नमः भवन्तये वारवस्पृतायुषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवेताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधनीनां पतये नमो नमः प्रकुभाय निषङ्गने एस्तेनानां पतये नमो नमः निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परवञ्चते स्तायूनां पतये नमो नमो निचरवे परचरायारण्यानां पतये नमो नमः श्रिताविभ्यो दिघागोंसद्भ्यो मुष्टतां पतये नमो नमः सिमद्भ्यो नक्तन्दरभ्यो प्रगुन्तानां पतये नमो नमः उष्णीशने गिरिचराय कलञ्चानां पतये नमो नमः इषमद्भ्यो
धन्वाभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयुच्छभ्यो विसर्गभ्यस्तवो नमो नमस्यभ्यो वद्यभ्यस्तवो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमः स्वपभ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठभ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यस्तभावद्भ्यस्तवो नमो नमः अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः आव्याधनेभ्यो विविद्धन्तेभ्यस्तवो नमो नमः उगनाभ्यस्त्रकोहतेभ्यस्तवो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमः रथेभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्सेनानिभ्यस्तवो नमो नमः क्षत्रुभ्यस्तङ्ग्रहेतृभ्यस्तवो नमो नमस्तक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः पुञ्जष्टेभ्यो निषादेभ्यस्तवो नमो नमः इषगर्भ्यो तन्वगर्भ्यस्तवो नमो नमः मृगेभ्यश्वनेभ्यस्तवो नमो नमः श्वभ्यश्वपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धकण्ठाय च नमः कवर्तने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिवविष्टाय च नमो मेढुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च आदराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वगल्भाय च नमो दघन्याय च बुध्न्याय च नमः सौभ्याय च प्रथर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशिषेनाय च आशरथाय च नमः शूराय च वखण्डते च नमो वर्मणे च वरोधने च नमो बिल्मने च कपदने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमथाय च नमो दूताय च प्रहिताय च नमो निषङ्गने च शिधुमते च नमः तीक्ष्णेशवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कार्त्याय च नीत्याय च नमः सूद्याय च ह्रस्याय च नमो नाद्याय च वेशन्ताय च नमः कूप्याय च वट्याय च नमो वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय सूर्यवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च लार्याय च नमः प्रदरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ट्याय च धेन्याय च नमः कत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः पिगोंझलाय च क्षयनाय च नमः कवृतने च बलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च कफ्फरेष्ठाय च नमो हृदयाय च नमेष्प्याय च नमः पागोंसव्याय च रदस्याय च नमः शुष्क्याय च हृत्याय च नमो लोप्याय च लोप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णसद्याय च नमः वगरमानाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमः वह्किरकेभ्यो देवानागो हृदयेभ्यो नमः विक्षेणकेभ्यो नमः विचन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धतस्पते दरद्रण्येन येषां पुरुषाणाम् येषां पशूनां मा भेर्मा रोमो येषां किञ्चनामतु यातेर्दृशवातनो शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति दयानो मृतदेवसे हिमागो रुद्राय दिवसे गवर्धने क्षयद्वीराय प्रभरामहे मतम् यथा नश्यमशद्विपदे चतुष्पदे विश्वं विष्णुग्रामे अस्मिन्नातरं मृडानो रुद्रोतनो मयस्पृथक्षयद्वीराय नमसा वधेमते यच्छन्तयोस्तमनरायते पिता ततश्यामतवरद्रप्रणीतो मानो महान्तमतमानो अर्भगं मान उक्षन्तमतमान उक्षितं मानावधीः पितरं मोतमातरं प्रियामानस्तनवो रुद्रदीर्षः मानस्तोकेतन येमान आयुषमानो घोषमानो श्वेशदीर्षः वीरान् मानो रुद्रभामितोऽवधीरः विश्वन्तो नमसावधेमते आरात्ते गोघ्नौतपुरुषघ्ने क्षयद्वीराशं नमस्मेते अस्तु रक्षातनो अधिचिदेव ब्रूह्यधातन शर्म इच्छद्विबरः स्तुः श्रुतङ्गर्तसतञ्यवानमृगन्न भीममपहत्नमग्रं मृडादरत्रयर्द्रस्तवानो अन्यन्ते अस्मिन्नपवन्दसेनाः परिणो रुद्रस्य हेतरवर्णक्तवरत्वेषसि धर्मत्रघायोः अवस्थिरामघवद्धस्तनश्वमेध्वस्तोकायतनय मृडयां ईढुष्टमशपतमशिवोनः भवा परमे वृक्षाय धिन्नधाय कृतं वसान आचर्पणाकं बिभ्रदाय हि विकिरदविलोह नमस्ते स्तु भगवः यास्ते सहस्रगो हेतयोन्यमस्मिन्नववन्दताः
सहस्राणि सहस्रधा बाहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागो सहस्रयोजने वधन्वार्धन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवाधि नीलग्रीवा श्रुतिकण्ठा शर्वाधाक्षमातराः नीलग्रीवा श्रुतिकण्ठा तवको रुद्रापश्रुताः ये वृक्षेषु तस्मिन्द्रा नीलग्रीवावलोहिताः ये भूतानामधिपतयवशिकासखवर्धिनः ये अन्नेषु विविध्यन्ते पात्रेषु विपदोदनानो ये पथां पथिरक्षय एलवृदायुविधः ये तीर्थानि प्रतिरञ्जसुगावन्तो नशङ्किनः य एतावन्तस्तभूयागुंससतिशोर्द्रावतस्थरे तेषागुं सहस्रयोजने वधन्वार्धन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिव्येशामन्नम्बातो वर्षमिदिवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु देयं विस्मायस्तनोद्वेष्टं वोदम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नो यो अप्सयो ओषधीश यो रुद्रो विश्वा भुवनाविवेश तस्मै रुद्राय नमोऽस्तु ॐ समुष्टिः यश्वसधन्वाय विश्वसक्षीतिवेशतस्य इक्ष्वा महेशौ मनसाय रुद्रन्नमो अभिर्देवमसरन्दवस्य अयं मे अस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एषदोऽयं शिवाभिमर्शनः ये ते सहस्रमयिदम्बाशा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थरसरुद्रोमाभिशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यदष्टदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः इदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुष्ठपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्धोदयेत्पुरुषः पादोऽस्त्येह भवात्मनः ततो विश्वं विक्रामतु शासनानशने अधि तस्माद्विराड्जायत विराजो अधिपुरुषः स जातोऽत्यरच्यत पश्चाद्भ्रमथोपरः यत्पुरुषेण हविषा देवायज्ञपतन्मता वसन्तोऽस्यासीदाज्यं ग्रीष्मयध्नश्शरद्धविः सप्तास्यासन् वृधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अवध्नन् पुरुषं पशुं यज्ञं बर्हिषु प्रोक्षन्नु पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्हयस्तये तस्माज्जज्ञात् सर्वहुतः संभृतं पृषदाज्यं पशुगुस्तागुस्तिक्रेवायव्यानो आरण्यान् ग्राम्यास्तये तस्माज्जज्ञात् सर्वहुतः ततः सामानजज्ञरे छन्दागोंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयाततः गावोह जग्निरे तस्मात् तस्माज्जाता अदावयः यत्पुरुषं यतधुः तदिधापि कल्पयन् मुखङ्गमस्य गो बाहु कावोरूपादाउच्यते ब्राह्मणो अस्य मुखमासीत् बाहोरादन्यः कृतः ऊरो ततस्तयद्वैश्यः पद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः यक्षो सूर्यो अजायत मुखादन्द्रस्ताग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यो समवर्तत पद्भ्यां भूमर्तिश्रोत्रादौ तथा लोकागो अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमहस्तवारे सर्वाणि रूपाणि विदत्युधीरः नामानि कृत्वा भवदन्यदास्ते धाता परस्ताद्यमदादहार शक्रः प्रविद्वान् प्रतिशस्तदस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तान् धर्मान् प्रथमान्यासन् ते हनाकं महिमानः सदन्ते यत्र पूर्वे साध्यासन् देवाः अभ्यस्सम्भोधः पृथिव्येरसाच्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टाव्यतदध्वोपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमर्तयः भवति
नान्यः पन्था विद्युतेजनाय प्रजापतिस्तरदगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीराः प्रजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये व्रतं ब्राह्मं जनयन्तः देवा अग्रे तद्ब्रवन् यस्त्वैवं ब्राह्मण विद्यात् तस्य देवा अशन्मसे ह्रीषदे लक्ष्मी सपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनशाना अमं मनशाना सर्वं मनशाना तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातुभेषितं छिन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्द्ययङ्गामश्वम्बुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमवह्मये श्रीर्मा देवी दुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्मये श्रियं चन्द्रां प्रभासां विशताज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायास्तु बाह्या अलक्ष्मीः उपैतमां देवसकः कीर्तिस्य मननाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धं ददातु मे क्षुत्तिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतेमसमृद्धिं च सर्वानुदन्तमेग्रहात् गन्धद्वारां दराधर्ष्यां नित्यपुष्टाङ्गरेशनीम् ईश्वरीकं सर्वभूतानां तामिहोपह्मये श्रियं मनसः काममाकोदिं वादसत्यमशीमहि पशूनां रूपमन्यस्य मैश्रेश्रयितांशः कर्तमेन प्रदा भूतामि सम्भवकर्तमां श्रियं वासय मे कुले मातरं पद्मालनीम् आपसृजन्तसिग्धानि केतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं विष्टिं पिङ्गलां पद्मालनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभोदङ्गावो दास्योश्वान् विन्देयं पुरुषानहम् महादेव्ये च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ जातवेदसे सनुवामसोमवराते यतो न दहाति वेदः स नः परुषा तद्दुर्गान् विश्वानावे वसन्तं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीगो शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वा पूस्तवृद्धे बहुलान् उर्वे भवातोकायतनयायुषयोः विश्वानिनो दुर्गः जातवेदस्य धनुनावादुरतादवरशी अग्ने अत्रिवन्मनसागरनानो अस्माकं बोध्यवता तनूनां पृतनाजतगो सहमानमुग्रमग्निगोः वैम परमा सुदस्तातु स नः परुषा तदुर्गान् विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषकमेड्यो अध्वरे सुतनात् होतानव्य सदस्ति स्वाञ्च आग्ने सर्वं विप्रयस्वास्मभ्यन्दसो भगमायुजस्व गोभर्जुष्टमैजोनिषकृन्दवे ऐन्द्रविष्णोरुणधन्तरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोक इहमादयन्तां कात्यायनाय विद्महे कन्यकुमार धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देवी नमः। शुद्धोदकस्नानं समर्पयामि, स्नानान्ते शुद्ध आचमनं समर्पयामि। ॐ शुद्धिवासामलान्ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतेमसमृद्धिं सर्वानिर्णतमे गृहात्।
महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देवी नमः वस्त्रयज्ञं समर्पयामि। ओम गंधद्वारांधराधरशां प्रतिपुष्टांगरेशनीं ईश्वरीगं सर्वभूतानां तामिहमप्पये श्रियं श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। विघ्नोपवीतार्थं कंचुकं समर्पयामि। ओम श्री ईर्मे भजतु लक्ष्मी ईर्मे नश्यतु श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। आभरणार्थे पुष्पाणि समर्पयामि। ओम मनसः काममाकोतिं वातः सत्यमशीमहि पशूनां रूपमन्नस्समैश्वरे श्रयतां वशः श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। दिव्य परिमल चंदनं समर्पयामि। ओम कर्तमेन प्रदा भूतामि संभव कर्तमा श्रियं वासय मे कुले मातरं पद्मालिनी श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। पुष्पाणि समर्पयामि। हरिद्रंसमयानीदं देवी कल्याणदायिनी सौभाग्यवर्धनं दिव्यं ददामि हरिवल्लभे श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। हरिद्रं समर्पयामि। ओम कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं मया देवी तुभ्यं दास्यामि सुन्दरी श्री महालक्ष्मी स्वरूपिणी श्री ललितापरा भट्टारिका देव्यै नमः। कुंकुम विलेपनं समर्पयामि। ओम अथः ओम ललितायै नमः। पादौ पूजयामि। ओम गिरिजायै नमः। गुल्फौ पूजयामि। ओम सुन्दर्यै नमः। जङ्घौ पूजयामि। ओम अपर्णायै नमः। जाननी पूजयामि। ओम हरिप्रियायै नमः। ऊरू पूजयामि। ओम पार्वत्यै नमः। कटिं पूजयामि। ओम आर्यायै नमः। नाभिं पूजयामि। ओम जगन्मात्रे नमः। उदरं पूजयामि। ओम मङ्गलायै नमः। कुक्षिं पूजयामि। ओम शिवायै नमः। हृदयं पूजयामि। ओम माहेश्वर्यै नमः। कण्ठं पूजयामि। ओम विश्ववन्द्यायै नमः। स्कन्धौ पूजयामि। ओम काल्यै नमः। बाहुं पूजयामि। ओम आद्यायै नमः। हस्तान् पूजयामि। ओम वरदायै नमः। मुखं पूजयामि। ओम सुवान्यै नमः। नासिकां पूजयामि। ओम कमलाक्ष्यै नमः। नेत्रे पूजयामि। ओम अम्बिकायै नमः। शिरः पूजयामि। ओम श्री ललितादेव्यै नमः। श्री महालक्ष्मीदेव्यै नमः। सर्वाण्यङ्गानि पूजयामि। सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यां मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत्परामम्बिकाम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावतां मयूखैः अहमित्येव भावे भवानी ध्यायेत् तद्मासनस्थां विकसितवदनां पद्मपत्रायदाक्षीं हेमाभां पीतवस्त्रां करकलदसिद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयधां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनतां सर्वतःपत्रदात्रीं सकुङ्कुमबले मलिका चम्बिका कस्तूरिकां समन्तहसिते क्षणां शचरदपाशाङ्कुशाम् अशेषधनमोहिनी वर्णमाल्यभूषाम्बरां जपाकुशभासुरां नृपविधो स्मरेतम्बिकाम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी त्रिविघ्नकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता
रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायिका निजारुणप्रभापूरा मज्जिब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरवेन्दमनश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजा दलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगणाभिविशेषिका वदनस्परमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरेवाह जलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्ततिरस्कारी नासाभरणभासुरा कदम्बमन्दिरे क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूता तपनोडपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारेतनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिप्रयोज्ज्वला कर्पूरवीटिकामोदा समाकर्षद्दिगन्तरा निजसल्लापमाधुर्या विनिर्भत्सति गच्छति मन्दस्मितप्रभापूरा मज्जित्कामेशमानसा अनाकलितसादृश्याचुपकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नग्रेवे शन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपनस्तनी नाभ्यालवाररोमालीलता फलकुचद्वयी लक्षरोमलताधारदासमन्नेयमध्यमा स्तनभारतलन्मध्यपट्टबन्धबलित्रया अरुणारुणकौस्तुम्भा वस्त्रभास्वत्कटीतटी रत्नकिङ्कणकारम्या रसनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोर्द्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपप्रक्षिप्तस्फरतूनाभजङ्गिखा गूढगुल्फा कूर्मवृष्णदीष्णप्रपदान्विता नखदीधितसञ्चन्ना नमज्जनतमोगुना पदद्वये प्रभाजाला पराकृतसौरहा शिञ्जानमनमञ्जीरमण्डितश्रीपदाम्बुजा मरालीमन्दगमना महालावण्यसेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधेनवल्लभा सुमेरमध्यशृङ्गस्था श्रीमन्नगरनायका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिखरसङ्घातस्तूयमानात्मै भव भण्डा सर्वधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरभरतसेविता अश्वारूढाधिष्ठिशास्त्वा कोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता गेयचक्ररथारूढा मन्त्रिणीपरसेविता गिरिचक्ररथारूढा दण्डनाथा परस्कृता ज्वालामालिकाक्षिप्ता वह्निप्राकारमध्यगा भण्डसैन्यवधोद्युक्ता शुक्रविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सका भण्डवत्रवधोद्युक्ता बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचिता विशङ्गवततोदशा विशक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पतश्रीगणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्रप्रहर्षिता भण्डा सुरेन्द्रन्मुक्ता शस्त्रप्रत्यर्शवर्षिणी कराङ्गुलिनखोत्पन्न नारायणदशाकृतिः महापाशुपतास्त्राग्नेन् निर्दिग्धासुरसैनिका कामेश्वरा स्निग्धर्धासभण्डासुरशून्यिका ब्रह्मोपेन्द्रमहेन्द्रादिदेव संस्कृतवैभवा हरनेत्राग्निसन्दग्धा कामसञ्जीवनौषधिः श्रीमद्भागवकोटैकस्वरूपमुखपङ्कजा कण्ठादः कटिपर्यन्तमध्यकोटस्वरूपिणी शक्तिकोटैकतापन्यकट्टितोभागधारिणी मूलमन्त्रात्मिका मूलकोटत्रयकलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तृता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी तटिल्लता समरचिश्चक्रप्रशंसिता महाशक्तिः कुण्डलिनी बिसुतन्ततनीयसी भवानी भावनागम्या भवारनिकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करे श्रीकरे साध्ये शरश्चन्द्रनिभारणा शातोदरी शान्तमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरवप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्नीश्वरा नीराकारागमथिनी निर्मदामतनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापापापनाशिनी निष्क्रोधा क्रोधसमनी निर्लोभा लोभनाशिनी निस्संशया संसैग्धी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदाभेदनाशिनी निर्नाशामृत्युमथिनी निष्क्रिया निष्परिग्रहा निस्तूला नीलचकुरा निरपाया निरत्यया निर्लभा दुर्गमा दुर्गा दुःखहन्ती सुखप्रदा
दुष्टदूरादुराचारशमने दोषवर्जिता सर्वज्ञासान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महातांडवसाक्षिणी महाकामेश महिषी महात्रिपुरसुंदरी चतुष्षष्टपदाराध्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटि योगनेकन सेवता मनविद्या चंद्रविद्या चंद्रमंडलमध्यगा चारुरूपा चारुहासा चारुचंद्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मनागसमप्रभा पंचप्रेता सनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञानघनरूपिणी ध्यानर्ध्यातुध्ययरूपा धर्म धर्म विवर्जिता विश्वरूपा जागरणी सुबंधे निधात्मिका सुप्ता प्राज्ञात्मिका दुर्या सर्वावस्था विवर्जिता सृष्टिकर्ती ब्रह्मरूपा गोप्त्री गोविंदरूपिणी संहारिणी रुद्ररूपा तिरोधानकरेश्वरी सदाशिवानुग्रहदा पंचकर्तुपरायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेषनिवशोत्पन्न विपन्न भुवनावलिः सहस्रशीर्ष शिवदना सहस्राक्षी सहस्रवाद आब्रह्म कीट जननी वर्णाश्रम विदायिनी निजाज्ञारोपनिगमा पुण्या पुण्यफलप्रदा श्रुतसीमंत सिंदूरी कृतपादाब्जतुलिका सकलागम संतोष शक्ति संबड़मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिकानाथ निधना हरि ब्रह्मेन्द्र सेविता नारायणे नादरूपा नामरूप विवर्जिता ह्रींकारे हरिमती हृत्या हेयोपादेय वर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणेरस्या रणकिंकिणमेखला रमा रागेन्द्रवदना रतिरूपा रतिप्रिया रक्षाकरे राक्षसग्नि रामा रमणलं पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगते गंधा करुणारसदाकरा कलावती कलालापा कांता कादम्बरी प्रिया वरदा वामनेना वारणे मदविह्फला विश्वाधिका वेदवेद्या विन्ध्या तरनिवासिनी निधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवर्धिर्मक्ता क्षेत्रबालसमर्चिता विजया विमला वंद्या वंदार्दनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनी संहृता शेषपादण्डा सदाचार प्रवर्तिका तापत्रयाग्निसंतप्ता समाह्लादनचन्द्रिका तरणीतावसाराध्या तन्मध्यातमोपः चितिस्पदलक्ष्यार्ध्याचितेकरस्वरूपिणी स्वात्मानन्दनवीभूतब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्षधीरूपा पश्यन्ती परदेवता मध्यमा वैखरीरूपा भक्तिमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गार रससम्पूर्णा जया जालन्धरस्थिता ओड्यानपेठनलया बिन्दुमण्डलवासिनी रहो यागक्रमाराध्या रहस्तर्पणदर्पिता सद्यप्रसादने विश्वसाक्षिणे साक्ष्यवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयना कुमुदाह्लादकौमुदी भक्तहार्दतमोभेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिशिवङ्करी शिवप्रिया शिवपरा षष्ठेष्टाषष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृति सन्ध्या द्विजबन्धनसेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीमम हेमानित्ययुवनामदशालिनी मदगूर्णदरक्ताक्षी मधुपाटलकण्ठभूः चन्दनद्रवदिग्धाम्बी चांपे कुसुमप्रिया कुशलाकोमराकारा कुरुकुल्लाकुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारकर्णनाथाम्बा तुष्टिः पुष्टिर्मदर्धुतिः शान्तिस्पष्टिमतेकान्तर्नन्दने विघ्ननाशिनी तेजोवती त्रणेना लोलाक्षी कामरूपिणी मालिनी हंसिने माता मलयाचलवासिनी सुमुखीर्णलये शुभ्रो शोभनासुरनायिका कालकण्ठे कान्तमते क्षोभने सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णातलोचना खट्वाङ्गादिप्रहरणावतनेकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसम्मृताडाकनीश्वरी अनाहताब्जनिलया श्यामा भावतनत्वया दंष्ट्रोज्ज्वला क्षमालाधिधरारुधिसंसदा कालरात्यादिशक्त्योघभृता
स्निग्धोदनप्रिया महावीरेन्द्रवदना राकन्यम्बास्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्राधिकाय दोबेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडानप्रीतमानसा समस्तभक्तसुखदा राकन्यम्बास्वरूपिणी स्वाधिष्ठानां भुजगताच्युतरवक्त्रमनोहरा शूलाध्यायितसम्पन्ना पीतवर्णादिगर्भिता मेधो निष्ठामतिप्रीता बन्धन्यासमन्विता लब्धन्यासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुदारूढा पञ्चवक्त्रास्तदंसिता अङ्कुशादिप्रहरणा वरदादिनिसेविता मुद्गोदना सप्तजिक्ता साकन्यम्बास्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसपति मुख्यशक्तिसमन्विता हरिद्राणैकरसिका हाकिनीरूपधारिणी सहस्रतलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदनप्रीतचित्ता याकन्यम्बास्वरूपिणी स्वाहा स्वधामतर्मेधा श्रुतिस्मृतिरणत्तमा पुण्यकीर्तः पुण्यलभ्या पुण्यश्रवणकीर्तना कुलोमचार्चिता बन्धमोचने बन्धुरालका विमर्शरूपिणी विद्या वियदादिगत्प्रसूः सर्वव्याधिप्रशमने सर्वमृत्युनिवारिणी अग्रगण्याचन्द्रूपा कलिकल्मषनाशिनी कात्यायने कालहन्त्रे कमलाक्षणसेविता ताम्बूलपूर्तमुखी दाडमेकुसमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनधिर्नयन्ती निखलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृडानमृतोर्लता महनीयादयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकंकरी भूता कमलाकोटिसेविता शिरस्तदा चंद्रनिभा भारतेन्द्रधनुः प्रभा हृदयस्तारप्रख्यात्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलत दीर्घाक्षी दरहासोज्वलन्मुखी गुरुमूर्तिर्गुणनिधिन् गोमाता गोहजन्मभूः देवेशी दण्डनेतस्थादरहाकाशरूपिणी प्रतिपन्मुख्यराकान्ता तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सतामरतमावानी सभ्यदक्षिणसेविता आदिशक्तिर्मेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डधरणी दिव्यविग्रह क्लीङ्कारी केवलागुह्या कैवल्यप्रदायिनी त्रिपरा त्रिजगन्धन्ध्या त्रिमूर्तिसुदशेश्वरी दक्षिणे दिव्यगन्धाढ्या सिन्धूरतलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपा मुद्रार्चिता लीलक्लुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारासु प्रतिष्ठा सदसद्रोपधारिणी अष्टमूर्तिर्दादैत्री लोकयात्राविधायिनी एकाकिनी भूमिरूपा निर्द्वैताद्वैतवर्जिता अन्नदावसुदावर्धा ब्रह्मात्मैकस्वरूपिणी बृहति ब्राह्मणे ब्राह्मे ब्रह्मानन्दाबलप्रिया भाषारूपा बृहत्सेना भावा भाववर्जिता सुखाराध्या शुभकरी शोभना सुलभागतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपेठ निवेशन निजाश्रिता राजलक्ष्मीः कोशनाथा सुतरंगबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षितादेति समने सर्वलोकवशंकरी सर्वार्धदात्री सावित्री सच्चिदानंदरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहां भागुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवप्रतिव्रता संप्रदायेश्वरी साध्वी गुरुमण्डलोरूपिणी कुलोतीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशी दक्षिणामूर्तिरूपिणी सनकादसमाराध्या शिवज्ञानप्रदायिनी चित्कलानंदिकलिका प्रेमरूपा प्रियंकरी नामपारायण प्रीता नंदी विद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्य प्रिया लयकरी लज्जालंभादिमन्दता भवदावसदावृष्टिः पापारणदवानना दौर्भाग्यतूलवातूला दराध्वान्तरविप्रभा भाग्याभजंत्रका भक्तचित्तकैघना घना रोगपर्वतदम्भोली मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महासना अपर्णा चंडिका चंडमुंडा शरणशोधिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्रयंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती दुधिरा यज्ञरूपा प्रियप्रदा दूराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दारकुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वदामुखी प्रतिग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्तांड भैरवाराध्या मंत्रिणी निस्तराज्यधूः त्रिपुरेशी जयस्तेना निस्त्रे गुण्यापरापरा सत्यज्ञानानंदरूपा सामरस्य परायणा
कपर्दने कलामाला कामधुः कामरूपिणी कलानिधिः काव्यकलारसज्ञारसदेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणां परं ज्योतिः परं धामः परमानुः परात्परा पाशहस्त्रा पाशहन्त्री परमन्तर्विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बाहुरूपावधार्चिता प्रसवित्री प्रदंडाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पंचाशत्पीठरूपिणी विशृंखला विभक्तस्था वीरमाता वेत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तनी चन्द्रसारा शास्त्रसारा मंत्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवार्णरूपिणी जन्ममृतधरा तत्त्वजन विश्रान्तिदायिनी सर्वोपनिषदुद्दिष्टा शान्तिदीतकलात्मिका गम्भीरागणनान्तस्था गर्भिता गानलोलुपा कल्पनारहिता काष्ठा कांता कांतार्धविग्रह कार्यकारणनिर्मुक्ता कामकीलतरंगिता कनत्कटकटाटंका लीला विग्रहधारिणी अदाक्षय निर्मुक्ता मुग्धा क्षिप्रप्रसादनी अंतर्मुख समाराध्या बहिर्मुखसदल दुर्लभा त्रिवर्गनलया त्रिस्था त्रिपरमारिणी निरामया निरालंबा स्वात्मा रामासुधा श्रुतिः संसारपंग निर्मग्ना समद्धरण पंडिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्यवर्धनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रमाभा वैष्णवी विष्णुरूपिणी अयो निर्यो निलया कूटस्थाकलरूपिणी वीरगोष्ठप्रिया वीरानेश्वरज्ञानादरूपिणी विज्ञानकलनाकल्यावदग्धावेन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यावसव्यमार्गस्था सर्वावद्वनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्धसमाराध्या चैतन्यकुसुमप्रिया सदोतिदा सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बदा कौलिनी केवलानर्घ्य कैवल्यप्रदायिनी स्तोत्रप्रिया सतमदेश्रुतसंस्तवैभवा मनस्वनी मानवती महेशी मंगलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिनी प्रगल्भा परमोतारा परामोता मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञप्रिया पंचप्रेतपंचादिशायिनी पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मला शंभुमोहिनी धराधर सदा धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता समात्मिका बंधुकुसमप्रख्या बाला लीला विनोदिनी सुमंगली सुखकरी शुभे षाढ्या सुवासिनी सुवासिन्य चनप्रीता शोभना शुद्धमानसा बिंदुदर्पण संतुष्टा पूर्वदा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी यौनमुद्रा त्रिखंडेशी त्रिगुणाम्बा त्रिकोणिका अनघात्मत चारित्रा वांछितार्थप्रदायिनी अभ्यासातिशेज्ञाता षडध्वातिरूपिणी अव्याजकरणामूर्तिरज्ञानपाददीपिका आपालगोपविददा सर्वानुल्लिङ्घितासना श्रीचक्रराजनल्या श्रीमत्त्रिपुरसुन्दरी श्रीशिवाशवजक्यैक्यरूपिणी लताम्बिका श्रीशिवाशवजक्यैक्यरूपिणी लताम्बिका श्रीशिवाशवजक्यैक्यरूपिणी ललिताम्बिका एवं श्रीलतादेव्यां नाम्नां सहस्रकं जगुः।